श्रीहरये नमः। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा। अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गतोऽभूत्। अङ्के पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन्। आचिक्षिपे किल शिशुसुतरां सुरुच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां। सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस। आकर्ण्य सोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः। सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते। ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ। बालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान्। तावत्तपोबलनिरुञ्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणार्द्रचेताः। त्वद्रूपचिद्रसनिलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः। त्वद्दर्शनप्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायने ते। तुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसि दरेण तथादरेण। तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावं। राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम्। इत्यूचुषी त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः। रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः। यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः सद्युद्धनिरतो विरतो मनुक्त्या। शान्त्या प्रसन्नहृदयाद्दनदादुपेतात् त्वद्भक्तिमेव सदृढामवृणोन्महात्मा। अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदे मुदितो यमास्ते। एवं स्वभृत्यजनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयोगान्। श्रीहरये नमः। श्रीकृष्णाय परब्रह्मणे नमः। नारायणाखिलगुरु भगवन्नमस्ते।